हिरण्यकुमारि धीमहि नो दुर्गे प्रचोदयात् भूमिर्भूम्नार्जोर्वरुणा अन्तरिक्षं वहित्वा तस्ते देवे प्रतिदेवनं नादमन्नात्मयायते आयन्तो पुष्यरत्रमेदनं मातरं पुनः इतरं च प्रियं सुवः त्रिविंशद्धामभिवादति वाक्पतङ्गाय शुश्रिय नक्तशवहर्दभिः अस्य प्राणादपानत्यन्तस्य ऋतिरोचना वेक्षन्मयि सत्सुवः यत्त्वा आकृत्वा परोवपमन्युनायतवर्ता विकल्पमग्ने तत्तव पुनस्तोत्तीपयामसि यत्ते मन्युपरो तस्यादधिवीमनुदत्तसे आदित्या विश्वे तद्दैवावसवस्य समाभरन्न मेधिनी देवी वसुन्धरा स्याकुसुता देवी वासवी ब्रह्मवच्चसपितॄणां स्तोत्रं चक्षुर्मनः देवी हिरण्यगर्भिणी देवी प्रसोदरे सदने सत्यायने सीता समुद्रवती सावित्री नो देवी मक्षिण्ये महोदरणी महोच्चरिष्ठतु ఒకసారి మీరు కూడా ఇక్కడ నిల్చుకోండి అందరూ కలిపి దిష్టి తీస్తాము తర్వాత మీరు వచ్చేది చూడు టెంకాయ కొడతాను అగ్గిపెట్టి అమ్మగారు అగ్గిపెట్టి అమ్మ కర్పూరం డబ్బా తీసి నా కూడా అగ్గిపెట్టి ओं ध्रुवं जयराजावरुणो ध्रुवं देवो बृहस्पतिः ध्रुवं दक्षिन्द्रस्ताग्निश्चराष्ट्रं धारयतां ध्रुवं ध्रुवेण अभिजाः तस्मै देवादिप्रवन्न अयं च ब्रह्मणस्पतिः अयं मुहूर्तः सुमुहूर्तः सुगन्धन्तो अयं मुहूर्तः सुमुहूर्तोऽस्तु ध्रुवं जयराजावरुणो ध्रुवं देवो बृहस्पतिः ध्रुवं दक्षिन्द्रस्ताग्निश्चराष्ट्रं धारयतां ध्रुवं ध्रुवेण अभिषाः तस्मै देवादिप्रवन्न अयं च ब्रह्मणस्पतिः ध्रुवं देवाजावरुणो ध्रुवं देवो बृहस्पतिः ध्रुवं दक्षिन्द्रस्ताग्निश्चराष्ट्रं धारयतां ध्रुवं ध्रुवेण हविषाः तस्मै देवादिप्रवन्न अयं च ब्रह्मणस्पतिः अयं मुहूर्तस्तु मुहूर्तोऽस्तु